श्री गुरुभ्यो नमः। हरि ओम। श्री चातुर्मास्य निमित्य भगवद्गीते पारायण। अतः प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राण आचार्य महतीं चमुं व्यूढां द्रौपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च ध्रुपदश्च महारथः दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुण्डिभोजश्च शैवश्च नरपुङ्गवः युधामन्यश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रोदोपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम। नायका मम सैन्यस्य संज्ञातं तान् ब्रवीमिते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्त्ये त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य संजनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विदद्योजै शङ्कां दद्म प्रतापवान्। तत्र शङ्काश्च वेयश्च पणवानकगोमुखाः सहसैवाभ्यहन्यं सहस्तस्तुमुलोऽभवत्। ततः श्वेतैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्को प्रदप्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः प्रौढं दद्मो महाशङ्कं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सौमदत्तिस्तथैव च द्रुपदो द्रौपदेया च सर्वसपृथिवीपते सौभद्रश्च महाबाहुः शङ्कां दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। अतः व्यवस्थितां दृष्ट्वा धार्तराष्ट्रं कपिध्वजः प्रवृत्ते शस्त्रसम्पाद्य धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह मयीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयामेच्युतां यावदेतान् निरीक्षेयं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्समानानवेक्षेयं य एतेऽत्र समागताः। धार्तराष्ट्रस्य दुर्बुद्धे युद्धे चिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम्। उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यत्स्तं पार्थ पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरासुरदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गान्धीवं संस्कृतेः स त्वक्चैव परिदस्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्या पितरः पौत्रा तथैव च पितामहाः मातुला श्वशुरा पौत्रा शालासम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किं नो मही कृते निहत्य धार्तराष्ट्रान्यने हन्यो का प्रीतिः स्यात् जनार्दन पापमेवाश्रये तस्मै हत्वैतानाततायिनः तस्मादर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखेन स्याम माधव यद्यपेतेन पश्यन् लोभोपहतचेतसः कुलक्षयकृतं दोषमित्रदोहे च पातकम् कथं न ज्ञेयमस्माभिः पापदस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्ण अधर्मोऽभिभवत्युत
अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरैते कुलज्ञानं वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माः शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहोबत महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारमशस्त्रं शस्त्रपाणयः दार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जयोवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थोपाविशत् विसृज्य सचरं शापं शोकसंविघ्नमानसः इति प्रथमोऽध्यायः अर्जुनविषादयोगः सम्पूर्णं कृष्णार्पणमस्तु।